त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसि ते विश्वं विश्वेशवन्द्या भवति
विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाष्टया ये त्वयि भक्ति नम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधार्यसिति विश्वं
विश्वा